गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गदहोरातत्त्वः गर्गमुनिः त्वद्गृहं विभो गतवान्। गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गदहोरातत्त्वो गर्गमुनि त्वद्गृहं विभो गतवान्। नन्दः अद नन्दित आत्मा नन्दिदात्मा वृन्दिष्टं मानयन् अमुं यमिनां मन्दस्मितार्द्रम् ऊजे त्वत्संस्कारान् विदातुम् उत्सुकति। नन्दोदनन्दितात्मा वृन्दिष्टं मानयन्नमुं यमुनां मन्दस्मितार्द्रमूजे त्वत्संस्कारान् विदातुम् उत्सुकति। यदुवंश आचार्यत्वात् सुनिवृत्तम् इदम् आर्यकार्यम् इति कथयन् गर्गः निर्गतपुलकः चक्रे तव स अग्रजस्य नामानि। यदुवंशाचार्यत्वात् सुनिवृत्तम् इदम् आर्यकार्यमिति कथयन् गर्गो निर्गतपुलक चक्रे तव स अग्रजस्य नामानि। कथम् अस्य नाम कुर्वे सहस्रनाम्नः हि अनन्तनाम्नः वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो। कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिचक्रे तव नाम रहसि विभो। कृषिधातु नकाराभ्यां सत् आनन्दात्मदां किल अभिलपद्। सत्तानन्दात्मदां किल अभिलपद्। जगद् अगकर्षित्वं वा जगदगकर्षित्वं वा कथयद् ऋषिः कृष्णनामते व्यतनोत्। कृषिधातु नकाराभ्यां सत्तानन्दात्मदां किल अभिलपद्। जगद् अगकर्षित्वं वा कथयद् ऋषि कृष्णनामते व्यतनोत्। अन्यान् च नामभेदान् व्याकुर्वन् अग्रजे च रामादीन् अधिमानुष अनुभावं न्यगदद् त्वाम् अप्रकाशयन् पित्रे। अन्यांश्च नामभेदान् व्याकुर्वन् अग्रजे च रामादीन् अधिमानुषानुभावं न्यगदद् त्वामप्रकाशयन् पित्रे। स्निह्यति यः तव पुत्रे मुह्यति सः न मायिकैः पुनः शोकैः द्रुह्यति यः सः तु नश्येत् इति अवदत् ते महत्त्वं ऋषिवर्यः। स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकै पुनः शोकै द्रुह्यति यः स तु नश्येत् इत्यवदत्ते महत्त्वं ऋषिवर्या। जेष्यति बहुतर दैत्यान् नेष्यति निजबन्धुलोकम् अमलपदं श्रोष्यसि सुविमलकीर्तिः अस्य इति भवद् विभूतिं ऋषिः ऊजे। जेष्यति बहुतर दैत्यान् नेष्यति निजबन्धुलोकममलपदं श्रोष्यसि सुविमलकीर्ति अस्येति भवद्विभूतिं ऋषिरूजे।
अमुना एव सर्वदुर्गं तरिदास्तकृदास्तम् अत्र तिष्ठध्वं हरि एव इति अनभिलभन् इत्यादि इति आदि त्वाम् अवर्णयद् सः मुनिः अमुनैव सर्वदुर्गं तरिदास्तकृदास्तमत्र तिष्ठध्वं हरि एव इति अनभिलभन् इत्यादि त्वामवर्णयत् स मुनिः गर्गे अदनुर्गते अस्मिन् नन्दादि नन्द्यमानः त्वं मद्गदम् उद्गतकरुणः निर्गमय श्रीमरुत्पुराधीश गर्गेदनुर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं मद्गदमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश।